शिवाष्टकं प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजं भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं शिम्भुमिसानमीरे गलेरूढमालं तनौ सर्पजालं महाकालकालम् गणेशाधिपलं जटा झूटगङ्गोत्तररङ्गैर्विशालं शिवं शङ्करं शिम्भूमे सनमेरे मण्डनं मण्डयन्तं महामण्डलं भष्मभूषधरन्तं हनादिम्यपारं महामोहरं। शिवं शङ्करं शिम्भूमि सानमीडे निवासं महाहट्टहासं महापापनासं सदा सुप्रकाशं उमेशं गणेशं गिरीशं महेशं शिवं शङ्करं शिम्भूमि सानमीडे गिरीन्द्रात्मजाृङ्गहातदेहम् गौरी संस्थितं सर्वदा पानगेहं परब्रह्मब्रह्मादिविभ्यमानं शिवं शङ्करं शम्भुमिसनमीडे कपालं त्रिशूलं कराभ्यं दधानं पदां भोजनं रायकामं दधानम् बलिवर्धयानं सुराणं प्रदानं शिवं शङ्करं शम्भुमि सानमीडे शरच्छन्द्रगात्रं गणानं त्रिनेत्रं पवित्रं दनेशस्य मित्रम् अपर्णा कलात्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमिसानमीडे रं सर्पहारं चिता भूविहारं भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शिम्भुमेशानमीडे स्वयं यः प्रभाते नरस्थूलपाणे पठे स्तोत्ररत्नं तिह्य प्राप्तरत्नम् सुपि सुपुत्रं सुधानं सुमित्रं कलत्रं विचित्रैः समाराज्यमोक्षं प्रयाति